धीं तानननन धृधृतानि तनि तुं धृतानि तुं तुं न धृतानि तुं तुं धृतानि तुं तनन तरधीं तानननन धृधृतानि तनि तुं धृतानि तुं तुं न धृतानि तुं तुं धृतानि तुं तनन तरधीं तानननन धृधृतानि तनि तुं धृतानि तुं तुं धृतानि तुं तुं धृतानि तुं तनन तरधीं तानननन धृधृतानि तनि तुं धृतानि तुं तुं न धृतानि तुं तुं धृतानि तुं तनन तरधीं तानननन धृधृतानि तनि तुं धृतानि तुं तुं न धृतानि तुं तुं धृतानि तुं तनन तरधीं